वासुदेवाय। अथ द्वितीयोऽध्यायः। श्रीशुक उवाच। एवं गतेऽथ सुद्युम्ने मनुर्वैवस्वतः सुरे। पुत्रिकामस्तपस्तेऽपि यमुनायां शतं समाः। ततो यजन्मनुर्देवमपत्यार्थं हरिं प्रभुम्। इक्ष्वाकुपूर्वजान् पुत्रान् लेभे स्वसदृशान् दश। प्रसद्रस्तो मनोः पुत्रो गोपालो गुरुणा कृतः। पालयामास गायत्रो रात्र्यां वीरासनव्रतः। एकदा प्राविशद्गोष्ठं शार्दूलो निशिवर्षति। शयानागावि उत्थाय भीतास्ता बभ्रमुर्व्रजे। एकां जग्राह बलवान् सा चुक्रोशि भयातुरा। तस्यास्तत्क्रन्दितं श्रुत्वा प्रसद्रोऽभिससारः। खङ्गमादाय तरसा प्रलीनोडुगडे निशि। अजानन्नः नद्बभ्रोः शिरः शार्दूलशङ्कया। व्याघ्रोऽपि वृक्रश्रवणो निस्त्रिंसाग्राहतस्ततः। निश्चक्राम्य वृषं भीतो रक्तं पथि समुत्सृजन्। मन्यमानो हतं व्याघ्रं प्रसद्रः परवीरः। अद्राक्षि स्वहतां बभ्रुं व्युष्टायां निशि दुःखितः। तं शशाप कुलाचार्यः कृतागसमकामतः। न क्षत्रिबन्धुः शूद्रस्त्वं कर्मिणा भविता मुना। एवं सप्स्तु गुरुणा प्रत्यग्रहणात् कृताञ्जलिः। अधारयत् व्रतं वीर ऊर्ध्वरेता मुनिप्रियं। वासुदेवे भगवति सर्वात्मनि परिमले। एकान्तित्वं गतो भक्त्या सर्वभूतसुहृत्समः। विमुक्तिसङ्गः शान्तात्मा संयताक्षो परिग्रहः। यद्रक्षयोपपन्नेन कल्पयन् वृत्तिमात्मनः। आत्मन्यात्मानमाधाय ज्ञानतृप्तः समाहितः। विचचार महीमेतां जडान्धबधिराकृतिः। एवं वृत्तो वनं गत्वा दृष्ट्वा दावाग्निमुत्थितं। तेनोपयुक्तकर्णो ब्रह्म प्रापो परं मुनिः। कविः कनीयान् विषयेषु निःस्पृहो विसृज्य राज्यं सह बन्धुभिर्वनं। निवेश्य चित्ते पुरुषं स्वरोचिषं विवेश कैशोरवयाः परं गतः। करुषान्मानवादासन् कारुषाः छत्रजातयः। उत्तरापथगोप्तारो ब्रह्मण्या धर्मवत्सलाः। द्रष्टाधाष्टमभूच्छत्रं ब्रह्मभूयं गतं चितौ। मृगस्य वंशः सुमते भूतज्योतिस्ततो वसुः। वसोः प्रतीकस्तत्पुत्र ओघवानोघवत्पिता। कन्या चौघवती नाम सुदर्शन उवाहताम्। चित्रसेनो नरिष्यन्ता द्रक्षस्तस्य सुतोऽभवत्। तस्य मीढ्वांस्ततः कूर्च इन्द्रसेनस्तु तत्सुतः। वीतिहोत्रस्त्विन्द्रसेनात् तस्य सत्यश्रवा अभूत्। पुरुश्रवाः सुतस्तस्य देवदत्तस्ततोऽभवत्। ततोऽग्निवेश्यो भगवान् अग्निः स्वयमभूत्सुतः। कानीन् इति विख्यातो जातुकर्ण्यो महान् ऋषिः। ततो ब्रह्मकुलं जात माग्निवेश्यायनं नृप। नरिष्यन्तान्वयः प्रोक्तो दिष्टवंशमतः शृणु। नाभागो दिष्टपुत्रोऽन्यः कर्मिणा वैश्यतां गतः। बलन्दनः सुतस्तस्य वत्सप्रीतिर्बलन्दनात्। वत्सप्रीतेः सुतः प्रांशुस्तत्सुतं प्रमतिं विदुः। खनित्रः प्रमतेस्तस्मात् चाक्षुषोऽथ विंशतिः। विंशति सुतोरम्भः खनिनेत्रोऽस्य धार्मिकः। करन्धमो महाराज तस्यासीदात्मजो नृप। तस्यावीक्ष्य सुतो यस्य मरुत्तश्चक्रवर्त्यभूत्।
संवर्तो याजयद्यम्बै महायोग्यङ्गिरः सुतः। मरुत्तस्य यथा यज्ञो न तथान्यस्य कश्चन, सर्वं हिरण्मयं त्वासीत् यत्किञ्चिच्चास्य शोभनम्। अमाद्यदिन्द्रः सोमेन दक्षिणाभिर्दुजातयः, मरुतः परिवेष्टारो विश्वे देवाः सभासदः। मरुतस्य दमः पुत्रस्तस्यासीद्राज्यवर्धनः, सुधृतिस्तत्सुतो जज्ञे सौधृतीयो नरः सुतः। तत्सुतः केवलस्तस्मात् बन्धुमान् वेगिवांस्ततः, बन्धुस्तस्याभवद्यस्य तृणबिन्दुर्महीपतिः। तं भेजे लम्बुसा देवी भजनीया गुडालयम्, वराप्सरा यतः पुत्राः कन्या चेड्विडाभवत्। तस्यामुत्पादयामास विश्रवाधनिदं सुतं, प्रादाय विद्यां परमां ऋषिर्योगेश्वरात् पितुः। विशालः सोऽन्ये बन्धुश्च धूम्रकेतुश्च तत्सुताः, विशालो वंशकृत् राजा वैशालीं निर्ममे पुरीं। हेमचन्द्रः सुतस्तस्य धूम्राक्षस्तस्य चात्मजः, तत्पुत्रा संयमादासीत् कृशाश्वः सहदेवजः। कृशाश्वात् सोमदत्तो भूद्यो स्वमेधैरिरस्पतिम्, इष्ट्वा पुरुषमापाग्र्यां गतिं योगेश्वराश्रितः। सौम्यदत्तिस्तु सुमतिस्तत्सुतो जनमेजयः, एते वैशालभूपालास्तृणबिन्दुर्यशोधराः। जय जय श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां नवमस्कन्धे द्वितीयोऽध्यायः। श्रीकृष्णार्पणमस्तु।